अथ श्रीमन्नारायणीयं चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम्। ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममीसुखासनं पङ्कजाद्यमपि वा भवत्पराः। तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत्या स्महे भवदुपासनोन्मुखाः। अस्फुटेव पुषिते प्रयत्नतः धारयेमधिशनां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रता मुद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः। ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं तत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परुच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदाधिवात् त्वत्समाधिविजये तु यः पुनर्मोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाशृण्यत्यज सुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्धतः सार्थमेव करणैर्निरीयते अग्निवासरवलरक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मनाद्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदे तवा वसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महोनिलयो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अच्छिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्छरन्तमनिलेश पाहि माम्। इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम्।
व्यक्ताव्यक्तमिदं किञ्चिदभवत् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युच्च तदामृतं च समभून्नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परानन्दप्रकाशात्मना कालाः कर्मगुणाश्च जीवनिवः विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामायुयुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठता नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपराक्तकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चक्षुभे त्रिभुवने भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदुदुस्तस्यास्य सहायक्रियाम् विकास्य द्विददुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयम् माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयम् जीवेऽस्मिन् खलु निर्विकल्पमहामित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहातत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलां विष्णो भवत्प्रेरणा सोऽहं च त्रिगुणक्रमा त्रिविधतामसाद्य वैकारिकः भूयास्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियामानिनो कृतदिशा वातार्कपाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् रुद्राशरीराक विदुविदि श्रीरुद्रशारीरकान् धूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्वन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्यो मततस्तच्चितविभो स्पर्शन्ततो मारुतम् तस्माद्रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनाद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् इति भूतगणस्ततेन्द्रियगणा देवाश्च जातः पृथक् नोषे कुर्भुवनाण्डनिर्मितविदौ देवैरमीभिस्तदा त्वन्नानाभिधसूक्तिभिर्नुतगुणस्तत्त्वान्यमुन्याविशन् चेष्टाशक्तिमुदीर्यता निघटयन् हैरण्यमण्डौ व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताः चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैष्करपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुरातिपसमां त्रायस्व सर्वामयात्
इति श्रीमन्नारायणीये विराट पुरुषोत्पत्ति वर्णनं नाम पंचमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयता यताङ्गतस्य पातालमीश तव पादतलौ वदन्ति। पादोद्वदेशमपि देवरसातलन्ते गुल्पद्वयं खलु महातलमद्भुतात्मन्। जङ्घे तलातलमतो सुतलाञ्च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम्। एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते। त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्दा छन्दांसि केशवगणास्तव केशपाशाः उल्लासिचिल्लयुगलं द्रुहिणस्य गेहम् पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वयुगलं तव नासिके द्वे लोपत्रपे च भगवन्नदरोत्तरोष्टौ तारागणश्च दशनाश्रमणश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयः सरगणा मुकरन्ध्रमग्निः देवाभुजासनयुगं तव धर्मदेवः स्पृष्टं त्वधर्म इह देव मनः सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्षा कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेष प्रजाप्रतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्तुष्ट्रसैन्दवमुखागमनन्तु कालः विप्रादिवन्नभवनो वदनाब्जबाहू चारूरुयुग्मचरणाङ्गकरुणाम्बुदेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोमा यदा दिवौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान्। इति श्रीमन्नारायणीये विराट देहस्य जगतात्मत्ववर्णनम् षष्ठं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि दाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् यो भूत्पीतरजो विकार विकसन्यन्यासि विकार
यो भूस्पीतरजो विकार विकसन्नानासि स्पृक्षारसः सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयम् बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतां पतेतपतपेत्येवं हि वैहायसि वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत्वमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाति जगद्भ्यो बहिः शोकक्रोधविमोहसत्त्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दगरे च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितो विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामावदातत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदी प्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणम् विश्वेशान्तवरूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुः सृष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासये दृष्ट्वा संभृत संभ्रमः कमलभूस्त्वत्पादपातोरुहे हर्षावेशवशौ वधो निपतित प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्सरूप परमित्याचष्टतान्त्यां भजे आताम्रे चरणे विनम्रमदतं बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रदोष्य नितरां तच्चित्तगूढस्वयम् सृष्टौ तं समुदैरयस्य भगवन्नुल्लासयोल्लागताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते।
नारायणाखिल गुरो भगवन्नमस्ते।